दुर्व्यादुर्यतरं वरं दुर्लभं सर्वदेवानां चतुष्षष्टिकलास्पदं पद्मादीनां वरान्तानां विधीनां नित्यदायकं समस्तदेवसंसेव्यम् अनिमाद्यष्टसिद्धिदं श्रीमद्ब्रह्मोक्तेन देवी प्रत्यक्षदायकं नवप्रीत्याद्य वक्ष्यामि समाहितमनः शृणु। अष्टोत्तरशतस्यास्य महालक्ष्मीस्तु देवता ह्रीं बीजपदमित्युक्तं शक्तिस्तु भुवनेश्वरी अङ्गन्या सत्करन्यासः साहित्यादिप्रकीर्तितः ज्ञानं वन्दे पद्मकरां प्रसन्नवदनां सौभाग्यदां भाग्यदां हस्ताभ्याम् अभयप्रदां मणिगणैर्नानाविधैर्भूषितां भक्ताभीष्टफलप्रदां हरिहरब्रह्मादिसेवितां पार्श्वे पङ्कजशङ्खपद्मनिधिवियुक्तां सदा शक्तिभिः सरसिजनयने सरोजहस्ते धवलतरां सुखदन्तमाल्यशोभे भगवति हरिवल्लभे मनोज्ञे त्रिभुवनभूरिहरिप्रसीदमग्र्यं प्रकृतिं विकृतिं विद्यां सर्वभूतहितप्रदां श्रद्धां विभूतिं सुरभिं नमामि परमात्मिकां वाचं पद्मालयां पद्मां शुचिं स्वाहां स्वधां सुधां धन्यां हिरण्मयीं लक्ष्मीं नित्यपुष्टां विभावरीं अधितिं च विधिं तीर्थां वसुधां वसुधारिणीं